हाँ राइट। तर्हि किमुक्तं तर्हि तत्र यदा अग्निशब्दे वर्तमानः यः अग्निसूत्रे अग्निर्ढक् इति वर्तमान अग्निशब्दः इति संज्ञा तत्र लक्ष्ये वर्तमानः अग्निशब्दः इति आनुपूर्वी एतयोः द्वयोः मध्ये किं भवति स्वरूपभेदः अपरत्र स्वरूपभेदः अस्ति। वृद्धि इति भिन्नं स्वरूपमस्ति, आदैच् इति भिन्नं स्वरूपमस्ति। अत्र केवलम् एषः एव एतदेव वैशिष्ट्यमस्ति। अग्नि इति संज्ञा अपि अस्ति, अग्नि इति सप्ति अपि अस्ति। ज्ञातं खलु? पूर्वमुक्तं तत्र व्याकरणशास्त्रे संरूपं शब्दस्य अशब्दसंज्ञा इति अस्ति। तेन कारणेन तत्र किम् अस्ति? संज्ञा वृद्धि सप्नि आदैच्। अग्निर्ढक् इत्यत्र संज्ञा अग्नि, सप्नि अपि अग्नि, सप्नि अपि अग्नि, स्वरूपभेदः नास्ति। अपरत्र स्वरूपभेदः अस्ति, कारणं तत्र वृद्धि इति एकं स्वरूपम्, आदैच् इति अपरं स्वरूपं, परन्तु अर्थः समानः। संज्ञा सप्नि वृद्धि इस् इक्वल् टु आदैच्। तत्र भेदः नास्ति, परन्तु स्वरूपभेदः अस्ति। स्वरूपभेदः अस्ति। अत्र तथा नास्ति। अत्र तादात्म्यम् अपि अस्ति, स्वरूपसाम्यमपि अस्ति। कारणम् उभयत्रापि अग्निरेव, अग्निर्ढक् इत्यत्रापि अग्नि एव अस्ति, लक्ष्ये अपि अग्निरेव अस्ति। अपरत्र तथा नास्ति। अपरत्र तु सूत्रे तत्र एक संज्ञा वृद्धिः अस्ति, लक्ष्ये आदैच् भवति इति भेदः अस्ति, स्वरूपभेदः अस्ति। अत्र स्वरूपभेदः स्पष्टः नास्ति, समानमस्ति इति अग्नि इति विषयः। तत्र अग्निर्ढक् इति सूत्रस्य सूत्रस्थ अग्निशब्दात् अग्निर्ढक् इति सूत्रस्थ अग्निशब्दात् ढक् प्रत्ययः न भवति। सूत्रे वर्तमानेन अग्निशब्देन लक्ष्ये वर्तमान अग्निशब्दात् प्रत्ययः भवति। लक्ष्ये वर्तमानात् अग्निशब्दात् उदाहरणे लक्ष्ये इति एक मिनिट विजेंद्र थोड़ा मैं आफ्टर 9 o'clock तर्हि स्पष्टम्। प्रयुज्यमानः लक्ष्ये वर्तमानः अग्निशब्देन सह, सूत्रे वर्तमानः अग्निशब्दः लक्ष्ये वर्तमानेन अग्निशब्देन सह किं भवति? सः सम्बन्धम् एति, सम्बन्धम् एति अग्निशब्देन लक्ष्यस्तेन अग्निश्रुत्या, अग्निशब्देन लक्ष्यस्तेन सम्बन्धं तादात्म्यम् एति प्राप्नोति इत्यर्थः, प्राप्नोति इत्यर्थः। तर्हि स्पष्टमस्ति। अग्निशब्दः तत्र सूत्रे वर्तमानः अग्निशब्दः, लक्ष्ये वर्तमानः अग्निशब्दः, सूत्रे वर्तमानः अग्निशब्दः लक्ष्यस्तेन अग्निशब्देन सह सम्बन्धम् एति। तत्र स्वरूप अभेदः। लक्ष्यस्थ अग्निशब्दः परतन्त्रः इति तत्र तावदुक्त्वा अग्रे स्पष्टम् आचार्येण तत्र कारिकायां कृतम् इति अहं पश्यामि। वयम् एतं कारिकाम् उक्त्वा अग्रिमां कारिकां प्रति गच्छामः। अग्निशब्दस्तथैवायम्, अग्निशब्दनिबन्धनः, अग्निश्रुत्यैति सम्बन्धम्, अग्निशब्दाभिधेयया, अग्रिमा कारिका। यो य उच्चार्यते शब्दो
यो यो य य उच्चार्यते उच्चार्यते शब्दो शब्दो नियतं न कार्यभाक् नियतं न नियतकार्यभाक् अन्यप्रत्यायने शक्तिः अन्यप्रत्यायने शक्ति न तस्य प्रतिबध्यते न तस्य प्रतिबध्यते यो य उच्चार्यते शब्दो यो य उच्चार्यते शब्दो नियतं न स कार्यभाक् नियतं नियतं न कार्यभाक् कार्यभाक् अन्यप्रत्यायने शक्तिः अन्यप्रत्यायने शक्तिः न तस्य प्रतिबध्यते न तस्य प्रतिबध्यते अस्तु। तत्र अन्वयं पश्यामः। यः यः उच्चार्यते यो यः इति यः यः उच्चार्यते शब्दः नियतं न सः कार्यभाक् अन्यप्रत्यायने शक्तिः न तस्य प्रतिबध्यते इति वदति। एवमस्ति उच्चारितः शब्दः यदा अग्निर्ढक् इति उच्चारितः शब्दः तस्मात् शब्दादेव ठकादि प्रत्ययाः अपि भवन्ति अर्थाः तु न भवन्ति। अर्थः इति अत्र उद्देशः नाम यदा अग्निपदार्थः ओरिजिनल फायर क्योंकि अग्निशब्दस्य अग्नि अर्थः अत्र अस्ति तस्मात् तु प्रत्ययः भवितुं न अर्हति। अग्निशब्दस्य अग्निः इति पदार्थः तस्मात् तु प्रत्ययः भवितुं न अर्हति। प्रत्ययः तु कस्यापि शब्दस्य शब्दादेव भवति। प्रत्ययः तु कस्मादपि शब्दादेव भवति। तस्मात् प्रत्ययस्य अधिकारी उच्चारितः शब्दः एव भवति। प्रत्ययस्य अधिकारी उच्चारितः शब्दः एव भवति तस्य कापि बाधा न भवति इति तस्य वस्तुतः एतस्य आशयः। तं प्रतिपादयितुम् आचार्यः इदानीम् अग्रिमां कारिकाम् उपस्थापितवान्। यो यः शब्दः उच्चार्यते यः यः अग्न्यादि यदा यः शब्दः अग्निर्ढक् इत्यत्र अग्निशब्दः वा भवतु जराया जरसन्यतरस्याम् इत्यत्र जरा शब्दः वा भवतु एवं भिन्न भिन्न अदे गुणः इत्यत्र गुणशब्दः वा भवतु तादृश स्त्रीभ्यो ढक् इत्यत्र स्त्री शब्दः वा भवतु एवं बहवः शब्दाः भवन्ति। स्त्री पुंसाभ्यां नञ् नञौ इति सूत्रं वा भवतु एवम् इत्यादि उच्चार्यते सः नियतं कार्यभाक् न भवति। यः अग्न्यादि शब्दाः सूत्रे उच्चारिताः ते वस्तुतः नियतं नियमानुसारी शास्त्रकार्यं कार्यभाक् न भवति। कार्यभाक् न भवति। तस्य केवलं ग्राहकत्वशक्तिमत्वेन संज्ञात्वात् तत्र ग्राह्यत्वशक्तिमत् कार्यत्वशक्तिमत् किम् अस्ति संज्ञायां किमपि न भवति। संज्ञा संज्ञिनं प्रत्याय्य स्वयं निवर्तते इति व्याकरणे न्यायः व्याकरणनियमः। संज्ञिनं प्रत्याय्य बोधयित्वा स्वयं निवर्तते इति अस्ति। संज्ञायाः कार्यं तावदेव। यदा देवदत्तः इति वयं वदामः देवदत्तः इति शब्दः देवदत्तः इति संज्ञिनं प्रत्याय्य देवदत्तः इति शब्दः निवर्तते। तत् सर्वदा चिरं न तिष्ठति। एकवारम् इदानीं तद् संज्ञिनं बोधयति पुनः तस्य कार्यं समाप्तं। संज्ञायाः कार्यं तावदेव अस्ति। तत्र नियमः अस्ति एषः व्याकरणनियमः संज्ञा संज्ञिनं प्रत्याय्य स्वयं निवर्तते इति नियमः।
तेन कारणेन तत्र किमस्ति यः यः शब्दः उच्चार्यते सः नियतं कार्यभाक् न भवति तस्य कार्येण सह कोऽपि सम्बन्धः नास्ति कार्यभाक् न भवति शास्त्रकार्याणि तस्मात् न भवति केवलं संज्ञा स्वभावः अस्ति तेषां शब्दानां तर्हि संज्ञा संज्ञिनं प्रत्याय्य स्वयमेव निवर्तते इति शास्त्रनियमः तेन तस्मात् सूत्रस्थ अग्निशब्दस्य कार्यमेतावदेव अस्ति लक्ष्यस्थ अग्निशब्दस्य बोधकत्वम् अन्यत् किमपि नास्ति सः नियतं सः न कार्यभाक् तस्य कार्यभाक् नास्ति कुत्रत्य शब्दस्य सूत्रस्थ अग्निशब्दस्य तस्य किं कार्यमस्ति सूत्रस्थ अग्निशब्दस्य कार्यं नाम लक्ष्यस्थ अग्निशब्दं प्रत्याय्य स्वयमेव निवर्तते तदेव संज्ञा अग्निसंज्ञा सूत्रे वर्तमानः अग्निशब्दः लक्ष्ये वर्तमानं संज्ञिनम् अग्नि प्रत्याय्य स्वयं निवर्तते इत्यर्थः तदेव अन्यप्रत्यायने शक्तिः अन्यप्रत्यायने अर्थात् कार्यभाक् न भवति तथापि अन्यप्रत्यायने अन्यप्रत्यायने इत्युक्ते कः अर्थः लक्ष्यस्थ अग्निशब्दस्य बोधने तस्य उच्चारितस्य तस्य इति तस्य उच्चारितस्य किं भवति अन्यप्रत्यायने तस्य शक्तिः कस्य शक्तिः सूत्रे वर्तमानस्य अग्निशब्दस्य शक्तिः न प्रतिपद्यते केनापि प्रकारेण तस्य बाधा नास्ति इत्यर्थः कथमस्ति शब्दः द्विविधः एकः शब्दः प्रत्याय्यः अपरः शब्दः प्रत्यायकः प्रत्याय्यः शब्दः अपि अस्ति प्रत्यायकः शब्दः अपि अस्ति सूत्रस्थः शब्दः प्रत्यायकः लक्ष्य तं प्रत्याय्य स्वयं निवर्तते तावदेव प्रत्यायकस्य कार्यमस्ति तदेव तत्र उक्तम् तेन कारणेन किमस्ति अन्यप्रत्यायने लक्ष्यस्थ अग्निशब्दस्य प्रत्यायने दमोदने तस्य शक्तिः सूत्रस्थ अग्निशब्दस्य अग्निशब्दः पुनरपि अहं वदामि उपलक्षणरूपेण वयं पश्यामः अग्निशब्दः वा भवतु जराशब्दः वा भवतु स्त्रीभ्यो ठक् इति सूत्रे स्त्रीशब्दो वा भवतु सर्वे शब्दाः सूत्रे वर्तमानाः सूत्रस्थाः शब्दाः लक्ष्यस्थानां शब्दानां बोधने प्रत्यायने तस्य शक्तिः सूत्रस्थ शब्दानां शक्तिः न प्रतिबध्यते तस्य कापि बाधा नास्ति न प्रतिबध्यते प्रतिबन्धक अभावात् इति अन्यप्रत्यायने तस्य कापि बाधा नास्ति अर्थात् अन्यमर्थं प्रत्याययितुं तस्य कापि बाधा नास्ति तस्मादेव एतदेव अस्माभिः मनसि स्थापनीयं शास्त्रनियमः संज्ञा संज्ञिनं प्रत्याय्य स्वयं निवर्तते इति अत्रापि अग्निशब्दः तत्र लक्ष्यस्थं वर्तमानम् अग्निशब्दं प्रत्याय्य स्वयमेव निवर्तते इति तस्य आशयः तावदेव अस्ति किञ्चित् रिपीटेशन् इव भवति पूर्वोक्त विवरणस्य परन्तु अत्र किञ्चित् तद् तस्य विस्तृतं विवरणम् अर्थात् प्रपञ्चः विवरणमस्ति विस्तारः पूर्वोक्तविषयस्य इतोपि विस्तारः कृतः आचार्येण यः यः शब्दः उच्चार्यते सः नियतं कार्यभाक् न भवति इति वयं ध्यानं कुर्मः
भवति इति अध्याहारं कृत्वा वयं तत्र तत् पूर्णविरामं कुर्मः। यः यः शब्दः उच्चार्यते सः नियतं कार्यभाक् न भवति। तथापि एषः शब्दः अपि अध्याहरणीयः। तथापि अन्यप्रत्यायने तस्य शक्तिः, तस्य इत्युक्ते सूत्रे उक्तस्य शब्दस्य शक्तिः इति अवबोधनाय स्थापयतु। तस्य शक्तिः इत्युक्ते सूत्रस्थशब्दस्य शक्तिः। तस्य इति सूत्रस्थशब्दस्य, तस्य इत्युक्ते सूत्रस्थशब्दस्य शक्तिः, बोधकत्वशक्तिः नाम किमस्ति? पदपदार्थयोः सम्बन्धः शक्तिः। शक्तिः न प्रतिबध्यते, तस्य कापि बाधा नास्ति इत्यर्थः। तस्य केनापि प्रकारेण कापि बाधा तत्र नास्ति इति तत्र इदानीम् उच्चारितस्य शब्दस्य कार्यभाक्त्वं नास्ति इति उक्तं। तस्मिन् विषये इदानीम् अग्रिमकारिकायां प्रतिपाद्येत। तद् वयं सोमवासरे पश्यामः। इदानीं वयम् एतस्य विवरणम्, एतस्य उच्चारणं, श्लोकपठनं कृत्वा वयम् अत्र समापयामः। योय उच्चार्यते शब्दो योऽयम् उच्चार्यते शब्दो नियतं न स कार्यभाक् नियतं न स कार्यभाक् अन्यप्रत्यायने शक्तिः अन्यप्रत्यायने शक्तिः न तस्य प्रतिबध्यते। न तस्य प्रतिबध्यते। तर्हि अत्र वयम् इदानीम् अद्यतनवर्गं समापयामः।